त्रिनेत्रभास्वती देवी रक्ताम्बरधरा शुभां रत्नाभरणसंयुक्तां नमामि कमलेश्वरीं सिंहवाहनमारूढां रक्तकमलमण्डितां लक्ष्मीं नारायणप्राणां वन्दे त्रैलोक्यसुन्दरीं ज्वालारूपां जगद्धात्रीं करुणामृतवर्षिणीं शरणागतपालिन्यै लक्ष्म्यै भक्त्या नमोऽस्तु ते। वेदवेदाङ्गसंसेव्यां मन्त्रतत्त्वप्रदायिनीं सिद्धिसम्पत्स्वरूपां तां नमामि वरदां शिवां श्रीचक्रनिलयां देवीं श्रीविद्यारूपिणीं परां भुक्तिमुक्तिफलप्रदां त्रिनेत्रां तां नमाम्यहं नवरत्नमयोलासां हारकेयूरशोभितां काञ्चनभरणोपेतां नमामि कमलप्रियां नारदादिमुनिसेव्यां सिद्धगन्धर्ववन्दितां भक्तानुग्रहदात्रीं तां नमामि परमेश्वरीं लक्ष्मीं कल्याणनिलयां शुभदां भक्तवत्सलां दुष्टघ्नीं दुःखनाशिन्यै नमोऽस्तु कमलेश्वरीम्।